पीताम्बर परिधान सर्वाभरण भूषितं सिद्धपद्मासन शान्तमेशारूढ चतुर्सुत दिनासञ्च सौवितन विराजितं सप्तहस्त चतुर्शृङ्ग सप्त पादार्चने गन्ध पुष्पाणि भूष पादार्चने ईशो देव प्रतिहन्तु सर्वाप पूर्वजात सौवेदयन्तो सएव जात सदनिश्चमान प्रत्यङ्गना तिष्ठतु प्रत्यङ्गना तिष्ठतु सर्वतः उथः रक्ष अनुवनयनि वज्रामि वैष्णवम शिवैष्णवातः पूर्वे रक्षतु गोविन्दाग्नेजागौडध्वज दक्षिणे वराहपाल्याङ्क सौरवायुवामधुसूदन उत्तरे श्रीधर पातु वैशान्य पातु वामन ऊर्ध्वे गोवर्धन लोके ददश्चानेत्र केशव एवं दश दिशर वासुदेव जगद्गुरु यज्ञस पुरुष शङ्ख पुष्टे षोडशी वामपाशे गदारखे दक्षिणे च सुदर्शन रखे उपेन्द्राचार्य ब्राह्मण ऋग्वेद रखे यजुर्वेद मधुगज समग्र बाण यजमान सपत्नीक पुंडरीक खणगतु उपविष्ट तुझे विभ्रा दष्टावे रक्षतु शंकर रक्षायम तुझ होम स्वयं निष्फलं भवे रोयना तो कहीं नहीं। प्रजापतये स्वाहा प्रजापतये पूर्वाधारः इंद्राय स्वाहा इंद्राय दक्षिणागारः अग्नये स्वाहा अग्नये पश्चिमागारः समाय स्वाहा समाय उत्तरागारः अंतरिक्ष स्वाहा अंतरिक्ष मध्ये ओम भो स्वाहा इदं भव ओम भव स्वाहा इदं भवः ओम स्व स्वाहा इदं स्व ओम भूर्भुव स्व स्वाहा इदं भूर्भुव स्व तन्नोऽग्ने वरुणस्य विद्वान् हलस्य शिष्टादधिकमनिकम सुशान्तु देशांसि प्रमुग्ध स्व स्वाहा इदम् अग्नि वरुणाः।